Dear readers, today we will be chanting Mahalakshmi Kavacha from Brahmavaivarta Purana. This Kavacha is given in the Ganapati Kanda of Brahmavaivarta Purana in 22nd Adhyaya. Let us chant. Narada Uvacha Avirbhuya Haristasmai Kim Stotram Kavacham Dadau Mahalakshmyascha Lakshmishaha तन्मे ब्रूहि तपोधन नारायण उवाच पुष्करे च तपस्तप्त्वा विरराम सुरेश्वरः आविर्बभूव तत्रैव क्लिष्टं दृष्ट्वा हरिः स्वयं तमुवाच हृषीकेशो वरं वृणु यथेप्सितं स च वव्रे वरं लक्ष्मीम् ईशस्तस्मै ददौ मुदा वरं दत्त्वा हृषीकेशः प्रवक्तुमुपचक्रमे हितं सत्यं च सारं च परिणाम सुखावहम् श्रीमधुसूदन उवाच गृहाण कवचं शक्र सर्वदुःखविनाशनं परमैश्वर्यजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरा दत्तं विष्टपे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वैश्वर्ययुतो विधिः बभूवुर्मनवः सर्वे सर्वैश्वर्ययुता यतः सर्वैश्वर्यप्रदस्यास्य कवचस्य ऋषिर्विधिः पंक्तिश्छन्दश्च सा देवी स्वयं पद्मालया वरा सिद्धैश्वर्यसुखेष्वेव विनियोगः प्रकीर्तितः यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत् मस्तकं पातु मे पद्मा कंठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मीः कमला पातु लोचने केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु ॐ ह्रीं श्रीं पद्मालयायै स्वाहा वक्षः सदावतु पातु श्रीर्मम कंकालं बाहुयुग्मं च ते नमः ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम् ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम् ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं धारयेत्तु यः कंठे वा दक्षिणे बाहौ स सर्वविजयी भवेत् महालक्ष्मीर्गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि इदं कवचमज्ञात्वा भजेल्लक्ष्मीं स मन्दधीः शतलक्षप्रजापेऽपि न मन्त्रसिद्धिदायकः नारायण उवाच तत्वा तस्मै च कवचं मन्त्रं वै षोडशाक्षरं सन्तुष्टश्च जगन्नाथो जगतां हितकारणम् ॐ ह्रीं श्रीं क्लीं नमो महालक्ष्म्यै स्वाहा ददौ तस्मै च कृपया चेन्द्राय च महामुने ध्यानं च सामवेदोक्तं गोपनीयं सुदुर्लभं सिद्धैर्मुनीन्द्रैर्दुष्प्राप्यं ध्रुवं सिद्धिप्रदं शुभं श्वेतचम्पकवर्णाभां शतचन्द्रसमप्रभां वह्निशुद्धां शुकाधानां रत्नभूषणभूषितां ईषद्हास्यप्रसन्नास्यां भक्तानुग्रहकारिकां सहस्रदलपद्मस्थां स्वस्थां च सुमनोहरां शान्तां च श्रीहरेः कान्तां तां भजे जगतां प्रसूं ध्यानेनानेन देवेन्द्रो ध्यात्वा लक्ष्मीं मनोहरां भक्त्या सम्पूज्य तस्यै च
चोपचारांस्तु षोडश स्तुत्वानेन स्तवेनैव वक्ष्यमानेन वासव नत्वा वरं गृहीत्वा च लभिष्यसि च निर्वृतिम्